शिवो महेश्वर शम्भु पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः शङ्करः शूलपाणिश्च कट्वाङ्गी विष्णुवल्लभः शिपिविष्णोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवशर्वस्त्रीलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालीकामारीः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालाकालः कृपानिधिः भीमपरशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रिय स्वरमयस्त्रयी मूर्तिरनीश्वरः सर्वज्ञ परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमय सोम पञ्चवक्त्र सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथ प्रजापतिः हिरण्यरेतादुर्दर्शो गिरीशो गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वी गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमदाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिस्तानो रहिर्बुध्नो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः मृड पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्तिभिदव्यक्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रधोरन्तस्तारकः परमेश्वरः एवं श्रीशम्भुदेवस्य नाम्नामष्टोत्तरं शतम्।